वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते प्रथमतः सर्वेषां स्वागतं व्याहरामि। अहं एसएलपी आञ्जनेय शर्मा। अद्य अनेकान्ताः अनुबन्धाः इति परिभाषाम् अध्यापयामि। तत्र पूर्वं पाठ्यस्य मुख्याः अंशाः ये सन्ति तान् सूचयामि। परिभाषायाः अवतारिकाग्रन्थस्य विवरणम्, अनुबन्धपदार्थविवरणम्, अनुबन्धाः अवयवाः वा न वा इति सन्देहे बीजकथनं, तत्र कश्चन सिद्धान्तः, तत्र षित्किदादौ समासव्यवस्था, हलन्त्यम् इत्यत्र अन्त्यशब्दः परसमीपबोधकः इति, तस्य लोप इति सूत्रे एषा परिभाषा निर्दिष्टा वर्तते इति उपसंहारः इत्येते विषयाः प्रधानतया भवन्ति। प्रसंगात् अन्येपि विषयाः यथावसरं व्याख्यास्यन्ते। अत्र परिभाषा विषये मूलग्रन्थः अतीव अल्पतया वर्तते इति कृत्वा तत् केवलं भवतां पुरतः श्रावयामि। अनेकान्ताः अनुबन्धाः, अनेकान्ताः अनवयवाः इत्यर्थः। ततः प्रागपि इत्संज्ञकाः अनुबन्धाः, तेषु अवयवानवयवत्वसन्देहे आह अनेकान्ताः अनुबन्धाः इति। अनेकान्ताः अनवयवाः इत्यर्थः। यो ह्यवयवः स कदाचित् तत्र उपलभ्यते एव, अयन्तु न तथा, तदर्थभूते विधेये कदाप्यदर्शनात् इति एतावद् वर्तते। अत्र विवरणीयांशः तु बहु वर्तते इति कृत्वा तत् विवरणम् अनन्तरं क्रियते। प्रथमतः मूलग्रन्थः, मूलग्रन्थे यावान् अंशः अस्ति तावान् अंशः भवतां पुरतः स्थापितः। इदानीं तत्र अनेकान्ताः अनुबन्धाः इत्यस्य अवतारिकाग्रन्थः एवं कथनात् प्राक् अस्माभिः किञ्चित् चिन्तनीयम् उपोद्घातरूपेण। इतः प्राक् व्याख्यानतो विशेषप्रतिपत्तिः न हि सन्देहादलक्षणम् इति प्रथमा परिभाषा, यथोद्देशं संज्ञापरिभाषम् इति द्वितीया, कार्यकालं संज्ञापरिभाषम् इति तृतीया, अनन्तरम् अनेकान्ताः अनुबन्धाः इति चतुर्थी परिभाषा। एवं तत्र प्रथमतः व्याख्यानतो विशेषप्रतिपत्तिः न हि सन्देहादलक्षणम् इत्यत्र अयुन् लन् सूत्रे नकारः द्विरनुबध्यते, किम् अयं वर्णोच्छित्ताविव नकारो द्विरनुबध्यते इत्युक्त्वा व्याख्यानाच्च द्विरुक्तितः इत्यादिना तत्र निर्णयः, विचारः, निर्णयश्च तत्र कृतः। इदानीम् इत्संज्ञकवर्ण सम्बन्धः प्रथमपरिभाषायाम् आगतः। अनन्तरं यथोद्देशं संज्ञापरिभाषं, कार्यकालं संज्ञापरिभाषम् इति परिभाषाद्वारा संज्ञाशास्त्र विषयः अपि बुद्धौ आगतः। इदानीं तत्र इत्संज्ञकवर्णविषये काचन शंका बुद्धौ उपस्थिता। संज्ञकवर्णाः अवयवाः भवन्ति वा, अवयविनः अवयवाः भवन्ति वा न वा इति कश्चन विचारः उपस्थितः। तत्पूर्वं
इत्संज्ञा बुद्धौ वर्तते, संज्ञाशास्त्रं बुद्ध संज्ञा च बुद्धौ वर्तते। अतः एतत् सर्वं मनसि निधाय इत्संज्ञा विषये विचारः कर्तव्यः इत्यभिप्रायेण एषा परिभाषा अत्र उपक्रान्ता इति अस्माकं उपोद्घातरूपेण अस्माभिः ज्ञातुं शक्यते। तत्र अनेकान्ताः अनुबन्धाः इति अवतारिका ग्रन्थः, तत्र किमिति अत्र अवतारिका ग्रन्थः कथमस्ति इत्युक्तं मूले इत्संज्ञकाः अनुबन्धाः तेषु अवयवानवयवत्वसन्देहे आह अनेकान्ताः अनुबन्धाः इत्येवं रूपेण तत्र अवतारिका ग्रन्थः वर्तते मूले। तत्र प्रथमतः परिभाषायाः अवतरणं कृत्वा अनन्तरं परिभाषाघटकपदार्थाः क्रियन्ते विव्रियन्ते अन्यत्र। परन्तु अत्र तु किं कृतं, पूर्वमेव अनुबन्धाः नाम के इति इत्संज्ञकाः अनुबन्धाः इति विवरणं दत्वा तेषु अवयवत्वं वा अनवयवत्वं वा ते इत्संज्ञकवर्णाः अनुबन्धशब्देन शब्दिताः ये वर्तन्ते ते अवयवाः भवन्ति वा न वा इति सन्देहे जाते एषा परिभाषा अत्र समाधानत्वेन अवतारिता इति भासते। तत्र एषा प्रक्रिया अनेकान्ताः अनुबन्धाः एकान्ताः अनुबन्धाः इत्यादिषु अनुबन्धपदम् अस्ति। अनुबन्धपदस्य अप्रसिद्धत्वात् इत्संज्ञकाः इति पूर्वमेव अवतारिकायाम् अर्थः दत्तः स्यात् नागेशभट्टैः। तत्र प्रथमतः अनुबन्धपदस्य अर्थः अस्माभिः निर्णेयः। इत्संज्ञकाः इत्युक्ते तु ज्ञायते, इदानीम् ऐवुण् इत्यादि सूत्रेषु अन्तिम यः हल् वर्तते तस्य हलञ्चम् इति सूत्रेण इत्संज्ञा भवति, सः अतः तत्र नकारः इत्संज्ञकः। एवम् अणादिप्रत्ययेषु नकारः हलञ्चम् इति सूत्रेण इत्संज्ञको भवति, अतः तादृशाः वर्णाः अपि इत्संज्ञकाः इति ज्ञायते। तेषाम् अनुबन्ध इति कथं व्यवहारः जातः इत्युक्ते अनुबध्यन्ते इति अनुबन्धाः इति अनु इत्युपसर्गपूर्वकात् बन्धधातोः कर्मणि घञ् प्रत्यये अनुबन्धशब्दः निष्पन्नः। तथा च अनुशब्दः अप्राधान्यवाची, बन्धशब्दः उच्चारणार्थकः। तथा च अप्राधान्येन उच्चारणविषयः। कस्य उच्चारणं? पाणिनेः शास्त्रकाराणाम् आचार्याणाम् यदुच्चारणं तद्विषयः इति। इत्युक्ते शास्त्रकर्तारः आचार्याः एते वर्णाः अप्रधानतया गृह्यन्ताम् इत्यभिप्रायेण एतान् वर्णान् उच्चरितवन्तः इति। तत्र अप्राधान्यं नाम किं कीदृशम् अप्राधान्यम् इत्युक्ते प्रत्ययादिषु पाणिनिना यत्र वर्णः उच्चरितः तस्य लक्ष्ये श्रवणं प्रधानतया फलम्। इदानीम् अण् प्रत्ययः कर्मण्यन् इति सूत्रेण अण् प्रत्ययः यदा विधीयते कुम्भकारः इत्यत्र अकारः लक्ष्ये श्रूयते, अतः च लक्ष्य श्रवणं प्रधानफलम्। परन्तु तादृश प्रधानफलम् अत्र नास्ति, किन्तु अप्राधान्येन उच्चारिताः अप्राधान्येन उच्चारणविषयाः इत्युक्ते अत्र किमर्थम् अण् प्रत्यये नकारः उच्चरितः इत्युक्ते लक्ष्ये श्रवणं भवतु इत्यभिप्रायेण न, लक्ष्यश्रवण अतिरिक्तं यत्किञ्चित् फलम् अचोयिणीति इति वृद्ध्यादिकं वा तादृशफलं भवतु इत्यभिप्रायेण उच्चारिताः। अतः लक्ष्य समवायातिरिक्त कार्यान्तराभिप्रायेण उच्चरितत्वम् अनुबन्धत्वम् इति अनुबन्धशब्दस्य अर्थः अस्माभिः निर्णेतुं शक्यते। तदेव व्याख्यातृभिः अपि उच्यते। अनुबन्धत्वम् आचार्यकर्तृक लक्ष्य समवायातिरिक्त कार्य समर्पक
उच्चारण विषयत्वम् आचार्यः नाम पाणिन्यादिः पाणिनिः कात्यायनः पतञ्जलिर्वा आचार्यः तत्कर्तृक लक्ष्य तत्कर्तृकम् उच्चारणं तत् किमभिप्रायेण लक्ष्य समवायातिरिक्त कार्य समर्पक उच्चारण विषयत्वं लक्ष्य समवायः नाम लक्ष्ये संबद्धत्वं लक्ष्ये श्रवणं तदतिरिक्त कार्यं नाम गुणवृद्धि निषेधादिकम् अथवा गुणवृद्धि संपादनं तादृश कार्य समर्पक उच्चारण विषयत्वम् अनुबन्धत्वं तादृश उच्चारण विषयाः ये वर्णाः ते अनुबन्धाः इत्युच्यन्ते। तत्र अनु इत्युपसर्गपूर्वकात् बन्धधातोः कर्मणि घञ् प्रत्यये कृते निष्पन्नः अनुबन्धशब्दः। अनु इत्युपसर्गः अप्राधान्यद्योतकः बध्नातिः उच्चारणार्थकः बध्नातिः नाम बन्धधातुः तेन उक्तलक्षणं सिद्धं भवति। इदानीं तत्र क्तवतु निष्ठा इति सूत्रेण क्तप्रत्ययः विधीयते खलु। क्तप्रत्यये ककारः इत्संज्ञकः। तत्र ककारः आचार्येण पाणिनिना किमर्थम् उच्चरितः? भूतम् इत्यादौ लक्ष्ये समवेता भवन्तु ककारादयः क्ताक्तवतु इत्यादि प्रत्ययेषु विद्यमानाः ककारादयः भूतं भूतवान् इत्यादौ लक्ष्ये समवेताः भवन्तु श्रुताः भवन्तु इति इच्छया न उच्चारिताः किन्तु तत्र तकारादय एव तादृश्यया इच्छया उच्चरिताः। अतएव भूतं भूतवान् इत्यादौ तकारः श्रूयते ककारस्तु न श्रूयते। इत्थं भूतम् इत्यादौ लक्ष्ये समवायातिरिक्तस्य कार्यस्य गुणादिप्रतिषेधात्मकस्य कार्यस्य संपादनाय कृत उच्चारण विषयत्वं ककारादौ वर्तते इति तेषाम् अनुबन्धत्वं संगतं भवति। ते अनुबन्धाः इति उच्यन्ते। अत्र लक्षणे केवलम् आचार्यकर्तृका इत्येव उक्तम् उपरि परन्तु पाणिन्याद्याचार्यकर्तृका इति किमर्थं नोक्तम् इति न चिन्तनीयं। यतोहि एतादृश प्रत्ययेषु अनुबन्धासञ्जनं न केवलं पाणिनीये दृश्यते। पाणिनेः ये आचार्य भिन्नाः आचार्याः वर्तन्ते पूर्ववर्तिनोऽपि आचार्याः तैरपि एतादृश अनुबन्धासञ्जनं क्रियमाणं दृष्टम्। अतः सर्वसंग्रहाय अत्र पाणिन्यादिपदं परित्यज्य आचार्य कर्तृक उच्चारण विषयत्वम् इत्येव तत्र निवेशितम् इति ज्ञातव्यम्। पाणिनेः पूर्ववर्तिभिः आचार्यैरपि स्वस्वव्याकरणे अनुबन्धाः कल्पिताः। अनुपूर्वात् बध्नातेः कर्मणि घञ् अनुरप्रधानवाची बध्नातिः उच्चारणार्थः अनुबन्धशब्दः योगरूढ्या इत्संज्ञकवर्णं बोधयति अवयवशक्ति मात्र स्वीकारे उच्चारणार्थकवर्णेषु अतिप्रसंगः स्यात् इत्यपि केचन अनुबन्धशब्दस्य व्याख्यानम् अथवा व्याख्यानावसरे एवं वदन्तः दृश्यन्ते। न केवलम् अनुशब्दः अप्राधान्यवाची किन्तु पश्चात् इत्यर्थ द्योतकोऽपि भवति तेन अन्योप्यर्थः लभ्यते अनुबन्धशब्दस्य तत् इदानीं विवृणोमि। अनुशब्दस्य पश्चात् इत्यर्थद्योतकत्वमपि प्रसिद्धं। नादयश्च अनादिप्रत्ययेषु नादयश्च अकारादौ वृद्ध्यादि कार्यार्थम् आचार्येण भावि कार्यदर्शिना अल्पिते पश्चात् निबद्धाः। तत्र कुंभकारः इत्यादौ कुरुञ् धातोः अकार एव दृश्यते कुरुञ् धातोः परतया परन्तु नकारः अनन्तरं योजितः। किमर्थं योजितः इत्युक्ते यदा अयम् अकारः कुंभकार इत्यादि रूपे निष्पादनार्थं रूपनिष्पादनार्थं कुरुञ् धातोः उपरि योज्यते तदा
तत्र वृद्धिया आभाव्यं वृद्धिरूपकार्यं सम्पादनीयम् इति तत्कार्यं भाविकार्यं मनसि निधाय पूर्वमेव पाणिना सूत्रनिर्माणकाले नकाराद्यनुबन्धाः अकारादिषु योजिताः। अतः पश्चात् योजिताः इति कृत्वा ते अनुबन्धाः इत्यपि वक्तुं शक्यन्ते। अत्र पश्चात् इत्युक्ते अण् इत्यत्र अकारात् अनन्तरं योजितः इति अर्थः अपि कदाचित् संगच्छेत्, परन्तु तन्मात्र स्वीकारे डुपचष्पाके इत्यादौ डु इति पच् अत्र वस्तु डुपचष्पाके इत्यत्र पच् इत्येव उद्दिष्टः शब्दः। डु इति तु पूर्वं वर्तते, ततः पश्चात् वर्तते षकारः। षकारस्य तु पश्चात् वर्तमानत्वात् इत्संज्ञा भवतु नाम अनुबन्धत्वं भवतु। पच् इत्यस्मात् पूर्वं विद्यमानस्य डु इत्यस्य कथम् अनुबन्धत्वम्? एवं डुकुणीकरणे टु नदी समृद्धौ इत्यादौ इ इन्धी दीप्तौ इत्यादौ च पूर्ववर्तीनां कथम् इत्संज्ञा कथम् अनुबन्धत्वम् इत्युक्ते तत्रापि डुपचष्पाके इत्यादौ अनुबन्धे डुशब्दे यद्यपि दैशिकपूर्वत्वं दृश्यते, यत्र च डुपचष्पाके इत्यादौ अनुबन्धे डुशब्दे दैशिकपूर्वत्वं दृश्यते तत्रापि कालिकपरत्वम् अस्त्येव। आचार्यस्य कल्पनायां पचुधातोः स्थितिः प्राक्कालिकी। डु इत्यस्य ष इत्यस्य च तत् तत् इत्युक्ते कल्पनं तत्कल्पनं तत्कार्यविशेषं त्रिं त्रिप्रत्ययम् अङ् प्रत्ययं च सम्पादयितुं तत्र संयोजनम् उत्तरकालिकम् इति वस्तुस्थितिः। अतश्च दैशिकपूर्वत्वं वर्तते चेदपि कालदृष्ट्या तेषां परत्वं वर्तते इति कृत्वा पश्चात् बध्यमानाः अनुबन्धाः इत्यपि वक्तुं शक्यते। तथा च लक्ष्ये श्रवणातिरिक्त कार्यसमर्पकाः इत्संज्ञकाः अनुबन्धाः इति अनुबन्धपदार्थः एवं रूपेण अस्माभिः ज्ञातव्यः। इदानीम् इत्संज्ञकाः अनुबन्ध अवतारिका ग्रन्थे इत्संज्ञकाः अनुबन्धाः इत्यस्य विवरणं दत्तम्। इत्संज्ञकानाम् अनुबन्ध इति व्यवहारः कथं जातः इति अस्माभिः दृष्टं, परन्तु अवयवाः वा अनवयवाः वा इति सन्देहः किमर्थं जातः इति सन्देहे अनन्तरं सिद्धान्तः। सन्देहः एव किमर्थं जातः इति चेत् एव तत्र विव्रियते। अत्र प्रथमतः अस्माभिः पदद्वयं ज्ञातव्यम्। उपस्थापकः उपस्थाप्यः इति शब्दद्वयं। कर्मण्यण् इति सूत्रे भगवता पाणिनिना यः अण् शब्दः उच्चरितः सः उपस्थापकः बोधकः इति पदैः इत्यादि पदैः व्यवह्रियते। इदानीं लक्ष्ये कुंभकारः इत्यादि लक्ष्ये यः अकारः श्रूयते सः अकारस्तु उपस्थाप्यः। सूत्रस्थ अण्पदेन अयं लक्ष्यस्थ अकारः उपस्थाप्यः अथवा बोध्यः इत्यादि पदैः व्यवह्रियते। अतश्च अत्र उपस्थापक इति उपस्थापितः उपस्थाप्यः बोध्यः इत्यादि पदानि प्रयुज्यन्ते लक्ष्यस्थ प्रत्ययादिषु। सूत्रस्थ प्रत्ययादिषु उपस्थापक बोधक स्थापक बोधक इत्यादि पदानि तत्र प्रयुज्यन्ते, अतः तत् मनसि स्थापनीयम्। इदानीम् उपस्थापके उपलभ्यमानस्य अनुबन्धस्य अवयवत्वम् अनवयवत्वं च दृश्यते। अवयवत्वं दृश्यते अनवयवत्वं च दृश्यते। अनवयवाः वा इति सन्देहः भवति। यथा तत्र कारणं किमित्युक्ते इदानीं काचन उदाहरणानि स्वीकृत्य पश्यामः। आटश्च इति सूत्रं कृतं पाणिनिना। आट् इत्यत्र
आकार एव बोध्यः लक्ष्ये वर्तते टकारः इत्संज्ञकः तत्र आट् इत्यत्र टकारः आकारस्य अवयवो वा न वा इदानीं यदि अनवयवः यदि न अवयवः तथा च आकारः अन्यः टकारः अन्यः उभयोः मिलित्वा एकः अर्थः नास्ति अर्थवत्वाभावात् अर्धवदधातुप्रत्ययः प्रातिपदिकं सूत्रेण प्रातिपदिकत्वाभावे तस्मात् सुबुत्पत्तिः न भवति आटः इति निर्देशः न संगच्छति एवं संयमोः सनी इत्यादिष्वपि यदि नकारः सकारस्य अवयवो न भवति तदा विशिष्टस्य अर्थवत्वाभावात् विशिष्टात् प्रातिपदिकत्वं न भवति विशिष्टात् सुबुत्पत्तिश्च न भवति अतः आटश्च इत्यादि निर्देशबलात् तस्य अवयवत्वं ज्ञायते अन्यथा समुदायस्य अनर्थकत्वेन अप्रातिपदिकत्वात् समुदायात् विभक्तेः दुर्लभत्वेन निर्देशासंगतिः एवं तस्य अनवयवत्वम् अपि लिंगं वर्तते उदीचां मांगो व्यतिहारे इति पाणिनिसूत्रं वर्तते तत्र मांगः इति निर्देशः वर्तते तत्र मेङ् प्रणिधाने इति धातोः आत्मा मे इत्यत्र एकारस्य आत्वं कृत्वा निर्देशः मांगः इति निर्देशः कृतः यदि मेङ् इत्यत्र ङकारः अनुबन्धः इत्संज्ञकः सः धातोः यदि अवयवः स्यात् तदा इदानीं मेङ् धातुः ङकारान्तो भवति येजन्तो न भवति ततश्च आदेश उपदेशेसिति सूत्रेण तत्र एकारस्य आकारः न भवति न च मांगः इति प्रयोगः न स्यात् असंगतः स्यात् अतः ज्ञायते इत्संज्ञकाः अनवयवाः यदि अनवयवाः भवन्ति ङकारस्य अनवयवत्वात् धातुः येजन्त इति कृत्वा आदेशोपदेशेसिति सूत्रेण आत्वं भवति मांगः इति व्यवहारः निर्देशः संगतो भवति अन्यथा इत्युक्ते अनवयवत्वं नास्ति चेत् मेङ् प्रणिधाने इति धातोः उपदेशे एजन्तत्वाभावेन आत्वा प्राप्त्य तन्निर्देशासंगतिः एवं अवयवाः इति स्वीकारेपि प्रमाणमस्ति अनवयवाः इति स्वीकारेपि प्रमाणमस्ति उभयथा दर्शनात् सन्देहः अवयवः वा न वा इति सन्देहः वर्तते एतत् सन्देहबीजं तत्र कश्चन सिद्धान्तः अनेकान्ताः अनुबन्धाः इति परिभाषया कथितः कश्चन सिद्धान्तः इदानीं वस्तुतः परमसिद्धान्तः इति न संज्ञकवर्णाः अवयवाः वा अनवयवाः वा इति सन्देहे कश्चन सिद्धान्तः अनया परिभाषया प्रतिपाद्यते अनेकान्ताः अनुबन्धाः इति अत्र परिभाषायाम् एकान्तशब्दः अवयववाची अनेकान्तशब्दः अनवयववाची तत्र अनुबन्धाः अनवयवाः इति परिभाषायाः अर्थः तत्र अनुमानेन एवं निर्णयः क्रियते व्याख्यातृभिः अनुबन्धाः बोधक अनवयवाः बोधकावयवत्वेन उपलब्धि विषयत्व अभावात् इति अनुबन्धाः बोधकावयवत्वेन उपलब्धि विषयत्वाभाववन्तः बोधकावयवत्वेन नोपलभ्यन्ते कुतः तदर्थभूते विधेये कदापि अदर्शनात् यो हि अवयवः सः कदाचित् विधेये उपलभ्यते यथा तिपि इकारः तिप्रत्यये इकारः सुप्रत्यये उकारः अवयवः सः भवति रमासु इत्यादौ उपलभ्यते एषः अनुबन्धस्तु न तथा तिप् सुबादौ पकारस्य क्वापि अनुपलब्धेः तिप्पु सुप्पु इति पकारः अनुबन्धः कुत्रापि लक्ष्ये नोपलभ्यते इदानीम् अत्र एकः अंशः अस्माभिः ज्ञातव्यः तदर्थभूते विधेये कदाप्यनुपलम्भात्
इत्यनेन अत्र किं ग्रन्थकर्तुः मनसि वर्तते इत्युक्ते बोध्यबोधकयोः इत्युक्ते शब्द अर्थयोः तादात्म्यम् अभेदो वा वर्तते। इदानीं यदि बोध्यस्य अवयवः तर्हि बोधकस्याप्यवयवो भवति। बोध्ये कदापि न दृश्यते, ततश्च बोधके दृश्यते चेदपि तस्य अवयवः न इति तस्य मनसि वर्तते इति ज्ञातव्यम्। एतदेव उक्तं मूले अनेकान्ताः अनवयवाः इत्यर्थः। यो ह्यवयवः स कदाचित् तत्र उपलभ्यत एव, अयन्तु न तथा तदर्थभूते विधेये कदाप्यदर्शनात् इति। ननु उक्तरीत्या अनुबन्धानाम् अनवयवत्व स्वीकारे अवयवावयविभावरूप संबंध अभावात्, इदानीम् अण् इत्यत्र अकारस्य नकारस्य च अवयवावयविभावरूप संबंधः नास्ति। एवं औष् अष्टाभ्य औष् इत्यत्र औकारः लक्ष्ये श्रूयते, तत्र शकारः अनुबन्धः, तयोः अवयवावयविभाव संबंधः नास्ति। ततश्च संबंधाभावे शु इत् यस्य सः शित्, कु इत् यस्य सः शित् इति षष्ठ्यर्थ बहुव्रीहिः न उपपद्यते इति शंका वर्तते। तत्र शु इत् यस्य इत्यत्र यस्य इत्युक्ते तत्र षष्ठी वर्तते खलु, षष्ठी अवयविभाव संबंधे षष्ठी जाता। यस्य शकारः अवयवः इत् सः शित् इत्यादि रूपेण अर्थो वक्तव्यः, परन्तु इदानीम् अवयवावयविभाव संबंधो नास्ति इत्युक्तं। तर्हि कथं षष्ठ्यर्थ बहुव्रीहिः भवतु? सामीप्यं यस्य इत्यत्र विग्रहे यस्य इत्यत्र षष्ठ्यः सामीप्यं संबंधः इति वदामः इत्युक्ते सामीप्यं तु षष्ठ्यर्थः न हि ब्राह्मणस्य कम्बल इत्युक्ते ब्राह्मण समीपवर्ती अन्यदीयः कम्बलः इति प्रतीयते इति प्रौढमनोरमादिषु अन्यत्र बहुधा निरूपितमस्ति। अतः षष्ठी अर्थः सामीप्यं कदापि न भवति। अतश्च शित् किदादौ कथं षष्ठ्यर्थ बहुव्रीहिः इति शंका अस्ति। शु इति यस्य सः शित्, कु इति यस्य सः कित् इत्यादौ समासो न स्यात्। शकारस्य अनवयवत्वेन यस्य इत्यत्र षष्ठ्यभाव, यस्य इत्यत्र इत्युक्ते विग्रहे षष्ठ्यभावात् इति तु न वाच्यम्। शित्वादि कार्य संपादनाय अनेकासित् सर्वस्य इति सर्वादेशत्वं खलु शित्वस्य कार्यम्, एवं अन्येषाम् अनुबन्धानामपि। एवं एतादृश शित्वादि कार्य संपादनाय समीपे अवयवत्वारोपेण समासादि संभवात्। तथा च तत्र समीपवर्तिनि वर्णे अवयवत्वम् आरोप्य अनवयवोपि अवयवत्वेन स्वीकृत्य तत्र षष्ठी संपाद्य षष्ठ्यर्थ बहुव्रीहिः कर्तुं शक्यते इत्यभिप्रायः। तेन यस्य समीपे शकारः इत् सः औषादिः षित्पदग्राह्यः। यथा जश्यशोषिः इत्यनेन तयोः जश्यशोः शि आदेशो विधीयते, तत्र विधेय समीपवर्तिनि शकारे अवयवत्वारूपेण षित् इति षष्ठ्यर्थ बहुव्रीहिः उपपद्यते। एवञ्च षित् इत्यस्य इत्संज्ञक शकार समीपवर्ती इत्यर्थः बोध्यः। एवं किदादिष्वपि कित् इत्यादिष्वपि बोध्यम्। वृक्षस्य शाखा इत्यादौ अवयवावयविभावरूप संबंधः षष्ठ्यर्थः मुख्यः। अत्र तु शित् कित् इत्यादौ तु गौणः इति भेदः। सामीप्यं तत् समीपवर्ती इत्युक्ते स्वोच्चारण अव्यवहितोच्चारण विषयत्वं सामीप्यम् इति अस्माभिर्ग्राह्यम्। इदानीं ग्रन्थकारः अनवयत्वं व्यतिरेकव्याप्त्या दर्शितवान्।
यथा शाखादिः अवयवः छेदनरूप कारणाभावे सति अवयविनि वृक्षे सर्वदा उपलभ्यते न तथा अनुबन्धः अयम् अनुबन्धः न अवयवः तत्र हेतुं वदति ग्रन्थकारः तदर्थभूते विधेये कदाप्यदर्शनात् इति अनुबन्ध नकारादि घटितं कर्मण्यन् इत्यादि सूत्रस्थं अनादि पदम तद्बोध्य विधेयं नाम लक्ष्य घटक अकारः कुंभकार इत्यादि लक्ष्य घटक अकारः तद्बोध्यः विधेयः तत्र कदाप्यदर्शनात् कदापि नकारः लक्ष्य कुंभकार इत्यादि लक्ष्ये न दृश्यते इत्यर्थः लक्ष्ये अनुबंध विदुर्मुक्तस्यैव पदार्थस्य उपस्थित्या विधेये न कदापि अनुबंधः दृश्यते इति भावः अनेन व्यतिरेक दृष्टान्तेन अनुबन्धानाम् उपस्थापकावयवत्वं सिद्धम् इत्युक्ते यथा शाखादिः तत्र अवयवः दृश्यते तथा अत्र अनुबन्धाः अवयवतया न दृश्यन्ते इति कृत्वा व्यतिरेक दृष्टान्तेन एतेषाम् अनवयवत्वं साधितम् इति ज्ञातव्यम् ननु शित्किदादौ समासव्यवस्था ननु उक्तरीत्या अनुबन्धानाम् अनवयवत्व स्वीकारे अवयवावयवीभावरूप सम्बन्धाभावात् सामीप्यस्य षष्ठ्यर्थत्वाभावाच्च शित्किदादौ शकारः इत्यस्येति षष्ठ्यर्थबहुव्रीहेः अनुपपत्तिः अत आह शित्किदिति अवयवत्वारोपेण यथा जश्यशोषिः इत्यनेन तयोः जश्यशोषि आदेशो विधीयते जश्यशोः शि आदेशो विधीयते तत्र विधेय समीपवर्तिनि शकारे अवयवत्वारोपेण शिदिति षष्ठ्यर्थ बहुव्रीहिः उपपद्यते एवञ्च शिदित्यस्य इत्संज्ञकशकार समीपवर्ती इत्यर्थो बोध्यः एवं किदादिष्वपि अत्र शित् किदादौ समीपवर्तिनि अवयवत्वारोपेण बहुव्रीहि समासः इति कथनं यद्वर्तते तत्र किं प्रमाणम् इत्युक्ते तत्र विधे प्रमाणमुच्यते उपदेशे जनुनासिक इति सूत्रस्थ भाष्यमेव प्रमाणं विधेय समीपवर्तिनि शकारादौ तदवयवत्वारूपे उपदेशे जनुनासिक इति सूत्रस्थस्य उपदेशपदस्य अभ्र आ अटितः इति प्रयोजन प्रतिपादन परं भाष्यं मानं तयो प्रमाणम् उपदेश ग्रहणाभावे आ अटितः इत्यत्र आङोनुनासिकच्छन्दसि इत्यनेन विहितस्य अनुनासिक आकारस्य आ अटितः अत्र आकारस्य आङोनुनासिकच्छन्दसि इत्यनेन अनुनासिकाकारः विहितः तस्य इत्संज्ञायाम् आदित्वेन आदितश्च इति इन्निषेधः स्यात् तत्र एवं वर्तते भोः उपदेशे जनुनासिक इति सूत्रे उपदेशपदं नास्ति चेत् उद्देशे विद्यमानस्य अनुनासिकस्य अचः अपि इत्संज्ञापत्तिः इति दोषः तत्र उपदेशः आद्योच्चारणं तत्र प्रकारान्तरेण इदानीं आकारः अनुनासिकः इति विधीयते अनन्तरं स्थानेन्तरतमः इति परिभाषा सहकारेण एवं शास्त्रान्तरसहकारेण यत्र आदेशः स्वरूपं निर्णीयते सः उद्देशः इत्युच्यते इदानीं अण् इत्यादिकं तु उपदेशः अभ्र अटितः इत्यत्र आङोनुनासिकच्छन्दसि सूत्रेण विहितः अनुनासिकाकारः उद्देशः तत्रापि इत्संज्ञा स्यात् इत्संज्ञायाम् इदानीम् अटधातुः आदिद् भवति आदित्वे आदितश्च सूत्रेण इन्निषेधः स्यात् अतः तद्वारणार्थम् उपदेशग्रहणं कृतम् अतः अत्र उपदेशत्वाभावात् इत्संज्ञा न भवति आदितश्च सूत्रेण इन्निषेधः न भवति इति तत्र भाष्यकारैः उक्तम् अतश्च इदानीम् अत्र अटितः इत्यत्र आकारः अटधातोः अवयवः नास्ति चेत् आदित् इति
तत्र व्यवहारः कथं भवति तत्र आदित् इत्यत्र आत् इति यस्य सः इत्यत्र षष्ठ्याः समीपवर्तित्वं सामीप्यम् अर्थः अथवा अवयवे समीपवर्तिनि अवयवत्वारूपं कृत्वा बहुव्रीहि समासे कृते एव आदित् इति व्यवहारः संगच्छते। अतः एतादृश भाष्यमेव सित्किदादौ बहुव्रीहि समास स्वीकारे प्रमाणम्। उपदेशे जनुनासिके इति सूत्र भाष्य भागः तत्र एवम् अस्ति। उपदेशे इति किमर्थम् अभ्र आ अपः इति दर्शितम्। एवम् उक्त्वा एवं तर्हि इत्कार्याभावात् तत्र इत्संज्ञा न भवति। अभ्र आ अपः इत्यत्र आकारस्य इत्संज्ञायामपि कार्यं नास्ति न भवति इति शङ्का कृता। ननु च लोप एव इत्कार्यं स्यात् इत्संज्ञायां तस्य लोपः भवति इत्युक्ते इति उक्तम् एकदेशिना। तस्य अकार्यं लोपः लोपः कदापि कार्यं न भवति इत्संज्ञा कार्यं न भवति। इह हि शब्दस्य द्व्यर्थ उपदेशः कार्यार्थो वा भवति उपदेशः श्रवणार्थो वा कार्यं चेह नास्ति। अभ्र आपः इत्यत्र कार्ये च असति यदि श्रवणमपि न स्यात् उपदेशः अनर्थकः स्यात्। अतः अत्र इत्संज्ञा न भवति इति उक्ते पुनः केनचित् उक्तम् इदमस्ति इत्कार्यम् इह अभ्र अटितः अनन्तरलक्षणायां सत्याम् इत्संज्ञायां समीपवर्तित्वेन आकारस्य इत्संज्ञायां जातायाम् आदितश्च इति निषेधः स्यात् तद्वारणमेव उपदेशग्रहणप्रयोजनम् इत्यादि उक्तं तत्र भाष्ये। तद् भाष्य संदर्भः दर्शितः। विधेय समीपवर्तिनि शकारादौ तदवयवत्वारूपे उपदेशे जनुनासिक इति सूत्रस्थ उपदेशपदस्य अभ्राटितः इति प्रयोजन प्रतिपादनपरं भाष्यं मानम्। उपदेशग्रहणाभावे अत्र काचन शङ्का जायते। वी छन् कठजिल सेनिर ढै न्यय फक् फेञ् यकक् ठकोरीहण कृशाश्वर्स्य कुमुद काश तृण प्रेक्षाश्म सखि संकाश बल पक्ष कर्ण सुतंगम प्रगदिन् वराह कुमुदादिभ्यः इति सूत्रेण कृशाश्वादिभ्यः छप्रचयो भवति रुस्यादिभ्यः कप्रचयो भवति इत्येवं रूपेण प्रतिपादनं कृतम्। तत्र इदानीं भवद्भिः समीपवर्तिनि अवयवत्वारूपेण आदित्वं श्यत्वम् इत्यादि स्वीक्रियते इत्युक्तं खलु। तथा सति अत्र कृशाश्वादिभ्यः छन् प्रत्ययो भवति इति वर्तते। छण् वर्तते अनन्तरं कप्रत्ययः वर्तते। इदानीं नकारः इत्संज्ञकनकारः छकारस्यापि समीपवर्ती भवति ककारस्यापि समीपवर्ती भवति। अतः इदानीं कृशाश्वशब्दात् छन् प्रत्यये कार्शाश्वीयम् इत्यत्र यथा तद्धितेषु च मादेः इति वृद्धिर्भवति तथा रुष्यकम् इत्यत्र रुष्यशब्दात् कप्रत्ययेपि तद्धितेषु च मादेः इति वृद्धिः प्राप्नोति इति शङ्का वर्तते। एवं नन्दिग्रहिपचादिभ्यो ल्युनिन्यचः इत्यत्र ल्यु निनि प्रत्ययोर्मध्ये नकारः वर्तते। अतश्च नित्वप्रयुक्तकार्यं ल्यु प्रत्ययेपि स्यात्। यथा ग्राही इत्यत्र यथा वृद्धिर्भवति एवं नन्दनः इत्यत्रापि वृद्धिः स्यात्। एवं अव्यये अयथाभिप्रेताख्याने कृयः क्त्वाणमुलौ इत्यत्र क्त्वा नमुल् इत्यत्र मध्ये नकारः वर्तते। नित्वप्रयुक्तकार्यं क्त्वा प्रत्ययेपि स्यात् इति एवं दोषः वर्तते खलु इति शङ्का जायते। तस्येदं समाधानं प्रमाणे द्वयसच दघ्नच मात्रचः इत्यत्र कृतेन दध्नचः चकारेण तदनुबन्धकृतं कार्यं तत्पूर्वस्यैव न तत्परस्य इति ज्ञाप्यते। इत्युक्ते तत्र यत्र उभयोर्मध्ये अनुबन्धः वर्तते तादृश अनुबन्धेन कार्यम् अनुबन्ध प्रयुक्तं कार्यं पूर्वस्यैव भवति न परस्य इति ज्ञाप्यते। तेन छन् इत्यत्र नित्वप्रयुक्तकार्यं छप्रत्यये एव भवति न तु कप्रत्यये। अत्र अन्यथा इदानीं प्रमाणे द्वयसच दघ्नच मात्रचः इत्यत्र यदि द्वयसच इत्यत्र चकारेणैव चकारः चित्वं दघ्नचित्तस्यापि उपयुज्यते। अतः पुनः तत्र चकारकरणम् एवं मात्रच मध्ये चकारकरणं च व्यर्थम्।
व्यर्थं सत् अनुबन्धकार्यं पूर्वस्यैव भवति इति ज्ञाप्यते, तेन दोषो न भवति। तथा अन्यथा द्वयसचः चकारेणैव दधनचोपि चित्वसिद्धौ दग्धचः चकारकरणं व्यर्थं स्यात्। एतदेव उक्तं मूले शित्किदादौ समीपे अवयवत्वारूपेण समासो बोध्यः। उञ्छन् कठेत्यादौ नित्वप्रयुक्तकार्यं पूर्वस्यैवेत्यादि तु व्याख्यानतः निर्णेयम्। हलन्त्यम् इत्यत्र अन्त्यशब्दः परसमीपबोधकः इति इत्यादि एतत् सर्वं मूले एवम् उक्तम्। एतदाशयः तत्र प्रकटितः। न चैवं शपः अकारः शित् न स्यात्। शपः शकारः शप् प्रत्यये अकारः वर्तते, तत्र शित्वं शकारः पूर्वं वर्तते इति कृत्वा तस्य इत्संज्ञायां यत् फलं तद् अकारे न स्यात्। शकारानुबन्धात् अकारस्य पूर्ववर्तित्वात् इति न च वाच्यं। सर्वेषाम् अनुबन्धानाम् अनुबन्धघटितात् बोधकात् पश्चाद्भावित्वम् इति पूर्वमेव अस्माभिः व्याख्यातम्। अर्थात् भवति इत्यादि सिद्ध्यर्थम् अकारः प्रथमम् आचार्येण कल्पितः, ततः तस्य सार्वधातुकत्व सम्पादनार्थं तत्र शकारानुबन्धः पश्चान्निबद्धः, तत्रापि पित् सार्वधातुकत्व सम्पादनाय पकारो निबद्धः। इत्थं सर्वे बोधकाः अनुबन्धात् पूर्वबोधकाः अनुबन्धात् पूर्वकालिका एव इति तात्पर्यम्। अतएव अनुबन्ध इत्यत्र अनु इत्युपसर्गः, पश्चात् इत्यर्थद्योतकः तत्र सार्थकः इति च पूर्वमेव निवेदितम्। इदानीं हलन्त्यम् इत्यत्र न च हलन्त्यम् इत्यनेन सुपः पकारस्य इत्संज्ञा न स्यात्। कुतः? अन्त्यशब्दस्य चरमावयवबोधकत्वात् पकारस्य च अवयवत्व अस्वीकारात् इति न च वाच्यम्। तत्र सुप् वधे पकारः अनवयवः, अन्त्य हलन्त्यम् इत्यत्र तु अन्त्य अवयववाचकः शब्दः। अत्र कथम् अन्त्यावयवत्वाभावात् इत्संज्ञा न स्यात् इति। एवम् आदिर्युटुडवः इत्यत्र आद्यवयवत्वं नास्ति। आदिशब्दः आद्यवयववाचकः, परन्तु इ इन्धि दीप्तौ तु नदी समृद्धौ डुक्रीकरणे इत्यादौ ते आद्यवयवाः न भवन्ति, तेषाम् इत्संज्ञा न स्यात्। एवं जस् इत्यत्र जकारस्य चुटु इति इत्संज्ञा न स्यात्। प्रत्ययाद्यौ चुटु इतौ स्तः इत्यस्य अर्थः। एवं ष्फप्रत्यये षकारस्य न स्यात्, षः प्रत्ययस्यादिः शः इत्स्यात् इत्यस्य अर्थः। अतः सर्वत्र अन्त्य आदिपदघटितेषु सूत्रेषु आद्यवयवानामेव इत्संज्ञा अन्त्यावयवानामेव इत्संज्ञा इति बोधितं, परन्तु एतेषाम् अनवयवत्वस्वीकारे न भवति इति शङ्का वर्तते। तस्य समाधानं किमित्युक्ते अत्र अन्त्यशब्दः परसमीपवाची, आदिशब्दः पूर्वसमीपवाची इति लक्षणया एवम् अर्थस्वीकार्यः। तथा सति सर्वे दोषाः अपगता भवन्ति। इयं परिभाषा तस्य लोपः इति सूत्रे निर्दिष्टा वर्तते। तत्र स्थितिः एवं वर्तते। अथ भाष्यस्थितिः, अथ यस्य अनुबन्धः आसज्यते किं सः तस्य एकान्तो भवति आहोस्वित् अनेकान्तः इति शङ्कां कृत्वा एकान्तस्तत्रोपलब्धेः, एकान्त इत्याह कुतः तत्रोपलब्धेः, तत्रस्थः तत्रस्थो हि असौ उपलभ्यते। तद्यथा वृक्षस्था शाखा वृक्षस्य एकान्तः उपलभ्यते इति एकान्तत्वपक्षः वर्णितः। अनन्तरं तत्र दोषः उक्तः, असरूप सर्वादेश दाप्रतिषेधे पृथक्त्वनिर्देशः अनाकारान्तत्वात् इति एकान्तत्वपक्षे दोषाः वर्णिताः। असरूपविधौ दोषो भवति। इदानीं कर्म वासरूपो स्त्रियाम् इति सूत्रेण असरूपः अपवादप्रत्ययः उत्सर्गस्य वाबाधको भवति इति। कर्मण्यन्यत्यनेन अण्प्रत्ययः आतोनुसर्गेकः सूत्रेण कप्रत्ययः। एतयोः अनवयवत्वे इदानीं स्वरूपः प्रत्ययः भवति। अत्र वासरूपन्यायः न प्रवर्तेत। असरूपः अपवादप्रत्ययः उत्सर्गस्य वाबाधको भवति। अत्र कविषये
अणपि स्यात्। यदि एकान्ताः भवन्ति तदा अण् इति नकारविशिष्टः क इति ककारविशिष्टः अतः असारूप्यं वर्तते इति विकल्पेन बाधकत्वं स्यात् तत्तु नेष्टम्। एवं सर्वादेशे च दोषो भवति। दिव औत् इत्यत्र तकार अनुबन्धसहितस्य अनेकाल्पं वर्तते इति कृत्वा अनेकाल्पात् सर्वादेशः प्राप्नोति, परन्तु दिव् इत्यत्र वकारस्यैव सः आदेशः इष्टः, तत्रापि दोषः भवति। एवं दाप् प्रतिषेधे पृथक्त्वनिर्देशः कर्तव्यः। दा धा घव दाप् इत्यत्र दाप् पदेन दैप् दापोः ग्रहणं कर्तव्यं, परन्तु इदानीं दैप् इत्यस्य ग्रहणं न भवति, अतः अदाब् दैपौ इति वक्तव्यं स्यात्। किं पुनः कारणं न सिद्ध्यति? अनाकारान्तत्वात्। दैप् धातुः आकारान्तो न, किन्तु पकारान्तः। ननु च आत्वे कृते भविष्यति। आदेश उपदेशे आत्वे कृते आकारान्तो भवति खलु, तद्धि आत्मं न प्राप्नोति। किं कारणम्? अनेजन्तत्वात् इत्युक्तम्। अतः एतद् भाष्य परिशीलने अत्र स्पष्टतया अनेकान्तानुबन्धाः इति परिभाषा स्पष्टतया निर्दिष्टा वर्तते। अतः एकान्तत्वपक्षे दोषप्रदर्शनात् अनेकान्तत्वपक्षाः अस्मिन् भाष्यभागे समर्थितः इति अस्माभिः स्वीकर्तुं शक्यते। अस्मिन् पक्षे नानुबन्धकृतमनेकाल्पं, नानुबन्धकृतमनेजन्तत्वं, नानुबन्धकृतमसारूप्यम् इति तिस्रः परिभाषाः पृथक् न स्वीकर्तव्याः भवन्ति इति लाघवमपि अस्ति। अत्र उपसंहारः। एवञ्च अत्र इदं ज्ञातव्यम्, अनेकान्ताः अनुबन्धाः इति अनुबन्धानाम् अनेकान्तत्वपक्षः महता प्रयासेन अत्र प्रतिपादितः। वस्तुतः सः सिद्धान्तपक्षो न, तत्र एकान्ताः अनुबन्धाः इत्येव पक्षः सिद्धान्तभूतः भवति। तादृश सिद्धान्तभूत अर्थप्रतिपादिका परिभाषा एकान्ताः अनुबन्धाः इति तु अनन्तरपाठे व्याख्यास्यते। अतः तत्र तद्विशेषं पश्यामः। तावत्पर्यन्तम् अत्र ये विषयाः ते एव ज्ञातव्याः, परन्तु इदं मनसि स्थातव्यम्, अयं पक्षः केवलं सिद्धान्तपक्षो न, केवलम् एकदेशी मतम् एव इति। एतावदुक्त्वा अत्र उपसंहरामि। अनन्तरपाठे पुनर्मिलामः। धन्यवादाः।